श्री गुरुभ्यो नमः। महाभाष्य ग्रंथे पस्पशाह्निकं पठन्तः स्मः। इतः पूर्वं सिद्धे शब्दार्थ संबंधे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति संपूर्णं वार्तिकस्य स्वरूपम्। आरंभे अयं प्रश्नः कृतः, कथं वा इदं शास्त्रम् आरब्धम् इति। तस्य उत्तरत्वेन एव सिद्धे शब्दार्थ संबंधे इति आरब्धम्। कथं पुनरिदं भगवतः पाणिनेराचार्यस्य लक्षणं प्रवृत्तम् इति प्रश्नः। कथं प्रवृत्तम् इति प्रश्ने कृते शब्दार्थ संबंधे सिद्धे सति, शब्दार्थ संबंधे सिद्धे सति लोक प्रयुक्ते लोकतः अर्थ प्रयुक्ते शब्द प्रयोगे शास्त्रेण धर्मनियमः क्रियते इति कथं प्रवृत्तम् इत्यस्य उत्तरत्वेन इदं वार्तिकम् अस्ति। तस्मिन् वार्तिके प्रथमं सिद्धे शब्दार्थ संबंधे इत्यत्र सिद्धशब्दस्य कः अर्थः इति महान् विचारः कृतः। अन्ते किमुक्तम्, अयं सिद्धशब्दः नित्यपर्यायवाची इति शक्ष्यामि चेनं नित्यपर्यायवाचिनं वर्णयितुं शकमर्षणे इति धातुः, अतः तथा स्वीकरोमि। इदानीं तत्सहे अहम् इत्युक्ते यद्यपि सिद्धशब्दप्रयोगे संशयः भवितुमर्हति, अयं सिद्धशब्दः नित्यपरतया प्रयुक्तः अथवा अनित्यपरतया प्रयुक्तः इत्युक्ते कार्यपरतया प्रयुक्तः इति संशयः भवेत्, तथापि मङ्गलार्थं तादृशश्रमम् अहं सहे इति शक्ष्यामि च येनं नित्यपर्यायवाचनं वर्णयितुम् इति तदुक्तं। तदनन्तरं शब्दार्थसम्बन्धे इत्यत्र सिद्धे इति पदार्थस्य शब्दार्थसम्बन्धे इत्यत्र शब्दशब्देन अन्वयः, अर्थशब्देन अन्वयः, सम्बन्धशब्देनापि अन्वयः सिद्धपदार्थस्य। एतैः त्रिभिः पदार्थैः साकं पृथक् पृथक् अन्वयः भवति वा इति पृष्टे सिद्धे शब्दे सिद्धे अर्थे सिद्धे सम्बन्धे इति उक्तं। तदानीं सिद्धे शब्दे इत्यत्र संशयः नास्ति, सिद्धे सम्बन्धे इत्यत्रापि संशयः नास्ति, सिद्धे अर्थे इत्यत्र संशयः इति पृष्टम्। अर्थशब्दस्य इत्युक्ते पदार्थत्वेन आकृतिः द्रव्यम् इति द्वयमस्ति, तदुभयमपि अस्माकम् इष्टमिति इतः पूर्वम् उक्तं। परन्तु अस्मिन् सन्दर्भे अर्थे सिद्धे इत्यत्र अर्थशब्देन यदि द्रव्यं गृह्यते तर्हि सिद्धे अर्थे इति न वक्तुं शक्नुमः। किं कारणं? द्रव्यम् अनित्यं। सिद्धे अर्थे इत्यत्र अर्थशब्देन यदि आकृतिः गृह्यते तर्हि तत् साधु। एवञ्च अत्र अर्थशब्देन कः पदार्थः अभिमतः इति प्रथमं पृष्टम्। आकृतिरूपपदार्थः एव अभिमतः इति प्रथमम् उत्तरितम्। एवञ्च सिद्धे अर्थे आकृतिरूप अर्थे सिद्धे नित्ये सति इत्युक्ते आकृतिः अपि नित्या, शब्दः अपि नित्यः, तयोः सम्बन्धः अपि नित्यः इति गम्यते। शब्दः घटः इति शब्दः, तस्य शब्दस्य अर्थः पदार्थः कः इत्युक्ते घटत्वं जातिः, तयोर्मध्ये विद्यमानः सम्बन्धः अपि नित्यः। एवञ्च सिद्धे शब्दे अर्थे सम्बन्धे एतादृशसन्दर्भे शास्त्रेण धर्मनियमः क्रियते इति अन्वयः, तत् साधु। तदनन्तरं किं पृष्टं, ननु द्रव्यमपि पदार्थः इति भवतां पक्षः अस्ति, तर्हि द्रव्यं पदार्थः इति पक्षे कथं विग्रहः इति पृष्टं। तदानीं सिद्धे शब्दे अर्थसम्बन्धे इत्युक्ते द्रव्यम् अनित्यं, परन्तु द्रव्येण साकं शब्दस्य यः सम्बन्धः विद्यते सः सम्बन्धः नित्यः एव इति तादृश अभिप्रायेण सिद्धे शब्दे अर्थसम्बन्धे इत्येवं वर्णनं कर्तव्यम् इति उक्तं। तदानीं संशयः, यदि द्रव्यरूपः अर्थः अनित्यः
तर्हि तादृश अनित्येन अनित्यद्रव्यरूप अर्थेन साकं शब्दस्य विद्यमानः सम्बन्धः नित्यः इति कथं वक्तुं शक्यते इति पृष्टं। तस्य उत्तरं दत्तम्। अत्र सम्बन्धः नाम योग्यतालक्षणः। एवञ्च द्रव्यरूपः अर्थः अनित्यः भवतु नाम तथापि तादृशद्रव्यरूप अर्थबोधकता विद्यते किल, बोधकता इति या शक्तिः, तादृशबोधकता शक्तिः एव अत्र सम्बन्धः योग्यता इति उच्यते। सा तावत् शब्दे सदा भवत्येव इति तद् उत्तरम्। एवं रीत्या प्रथमः पक्षः पाठितः। तदनन्तरम् अत्रैव विचारे द्वितीयः पक्षः इत्युक्ते द्रव्यं नित्यम् आकृतिः अनित्या इत्युक्तम्। इतः पूर्वं तावत् आकृतिशब्देन जातिः गृहीता। अत्र द्वितीयविचारसन्दर्भे तावत् आकृतिशब्देन तत्र अवयवसन्निवेशविशेषः गृह्यते। द्रव्यशब्देन मूलभूत उपादानपदार्थः गृह्यते। इतः पूर्वं तावत् द्रव्यशब्देन घटः गृहीतः, अतः घटः अनित्यः इति प्रस्तुतम्। आकृतिशब्देन जातिः गृहीता, घटत्वं जातिः नित्या इति तथा विचारः प्रस्तुतः। अत्र किम् इत्युक्तं, द्रव्यशब्देन सर्वस्यापि पदार्थस्य मूलभूत उपादानपदार्थः भवेत् किल, सः नित्यः एव इति तदर्थम् उदाहरणद्वयं दत्तम्। एवञ्च द्रव्यं नित्यम्, आकृतिः अनित्या। आकृतिः नाम रूपम्, अवयवसन्निवेशविशेषः, सः अनित्यः। उपादानं उदाहरणं दत्तं। मृत् द्रव्यम्, उपादानद्रव्यम्, उपादानभूतं वस्तु, तत् नित्यं विद्यते। तत्र आकृतिः इत्युक्ते घटस्य कृते काचन आकृतिः विद्यते, सन्निवेशविशेषः। तादृशसन्निवेशविशेषः यदा तस्यां मृदि सम्बद्धः भवति तदानीं सा एव मृत् घटः इत्युच्यते। तादृश कम्बुग्रीवादयः कम्बुग्रीवादयः आकृतयः सन्निवेशविशेषाः, अवयवसन्निवेशविशेषाः यदि अपगच्छेयुः तर्हि द्रव्यम् इत्युक्ते मूलभूतं वस्तु मृदेव अवशिष्यते। एवञ्च द्रव्यं नित्यम्, आकृतिः अनित्या। अतः द्रव्यं पदार्थः इति पक्षे एव कथम् अन्वयक्रमः इत्युक्ते सिद्धे शब्दे, सिद्धे द्रव्यरूपे अर्थे, सिद्धे सम्बन्धे इति। यदा तावत् आकृतिः तदानीं सिद्धे शब्दे, सिद्धे अर्थसम्बन्धे इत्युक्ते आकृतिरूप अर्थेन साकं यः सम्बन्धः तस्मिन् सम्बन्धे नित्ये सति इत्येवं वक्तव्यमिति द्वितीयः पक्षः प्रस्तुतः। तदनन्तरं किं कृतं, ननु आकृतौ अपि एषः विग्रहः न्याय्यः इत्युक्तम्। इत्युक्ते शब्दस्य द्रव्यं वा अर्थः भवतु, आकृतिः वा अर्थः भवतु, उभयोः अपि पक्षयोः सिद्धे शब्दे, सिद्धे अर्थे, सिद्धे सम्बन्धे इति अन्वयः साधुरेव। इत्युक्ते सिद्धे अर्थे इत्यत्र द्रव्यरूप अर्थः अपि नित्यः सिद्धः, आकृतिरूप अर्थः अपि सिद्धः नित्यः एव। ननु आकृतिः अनित्या इति इदानीम् उक्तं किल, अवयवसन्निवेशविशेषः अनित्यः इति उक्तं किल इति पृष्टे तत्र वदति भाष्यकारः, ननु अस्मिन् इत्युक्ते एतस्यां मृदि सा आकृतिः अनित्या, अत्र तावत् नोपलभ्यते, परन्तु अन्यत्र सा आकृतिः उपलभ्यते। सा आकृतिः इति जातिः वा भवतु अथवा अवयवसंस्थानं वा भवतु, तद् उभयम् अन्यत्र उपलभ्यते इति कृत्वा अत्र व्याख्यातारः वदन्ति, अन्ततो गत्वा अस्माकं बुद्धौ उपलभ्यन्ते। सर्वमपि विनष्टं, सर्वापि जातिः विनष्टा इति स्वीक्रियतां, सर्वोपि अवयवसन्निवेशविशेषः विनष्टः इति स्वीक्रियतां, तथापि बुद्धौ विद्यते किल। अतः बौद्धपदार्थम् अङ्गीकृत्य द्रव्यमपि नित्यम्, आकृतिः अपि नित्या एव। एवञ्च उभयोः अपि पक्षयोः अयम् अन्वयः साधुरेव। अन्वयः कथमित्युक्ते सिद्धे शब्दे अर्थे सम्बन्धे इति। आकृतावपि पदार्थे एष विग्रहो न्याय्यः सिद्धे शब्दे अर्थे सम्बन्धे च इति। ननु च उक्तम् आकृतिरनित्या इति प्रश्नः। नैतदस्ति नित्या आकृतिः, ननु तत्र तावत् तथा मया उक्तं, परन्तु इदानीं वदामि आकृतिः नित्या एव। कथम् इत्युक्ते न क्वचित् उपरता इति कृत्वा एकस्मिन् स्थले अथवा एकस्यां मृदि सा उपरता इति कृत्वा सर्वत्र
तत् घटत्वं जातिः वा भवतु अवयवसन्निवेशविशेषः आकृतिः वा भवतु तदुभयम् उपरतं न भवति। क्वचित् उपरता इत्युक्ते अनभिव्यक्ता इति कारणात् सर्वत्र अनभिव्यक्ता इति न, अन्यत्र अभिव्यक्ता एव भवति। द्रव्यान्तरस्था तु उपलभ्यते इत्युक्ते अन्यस्यां मृदि सा तद्घटत्वं भवितुमर्हति, अन्यस्यां मृदि अवयवसन्निवेशः भवितुमर्हति। अथवा द्रव्यान्तरमिति मृदेव त्यज्यतां, रजते तद्घटत्वं यदि उपलभ्यते तदानीं रजतघटः भवति, तत्र सा आकृतिः अपि उपलभ्यते। एवञ्च द्रव्यान्तरस्था उपलभ्यते एव। अतः द्रव्यम् उपादानं वस्तु अपि नित्यं, तत्र आकृतिः अथवा जातिः इत्येतदुभयमपि नित्यमेव इति वदति। अथवा तदनन्तरं तत्र नित्यशब्देन नित्यशब्दस्य यः अर्थः अस्माभिः गृहीतः स एव असाधु इति वदति। तत्र षड्भावविकाराः इति वदन्ति। सर्वेषामपि भावानां विकाराः, भावानां नाम पदार्थानां विकाराः भवन्ति। जायते इत्युक्ते प्रथमं सर्वमपि वस्तु प्रथमं जायते, तदनन्तरं तावत् वर्धते, किञ्चित् कालपर्यन्तं तावत् वृद्धिः भवेत्, वर्तते, किञ्चित् कालपर्यन्तं तथैव भवति इत्युक्ते वृद्धिः अपि नास्ति, तत्र क्षयः अपि नास्ति। तदनन्तरं विपरिणमते इत्युक्ते तत्र किञ्चिदिव परिणामः भवति, तदनन्तरं क्षीयते, क्षयः भवति, तदनन्तरं नश्यति, तत् सः पदार्थः नष्टः भवति। इति षड्भावविकाराः। एवञ्च एते षड्विकाराः यदि भवेयुः तर्हि ते सर्वेपि पदार्थाः अनित्याः। एते विकाराः यदि न भवेयुः तर्हि सः पदार्थः नित्यः इति सर्वत्र एवं विश्वासः अस्ति। परन्तु इदानीं भाष्यकाराः वदन्ति न एवं रीत्या षड्भावविकाराः यदि भवेयुः तर्हि ते पदार्थाः अनित्याः इति अनित्यत्वस्य एतत् लक्षणं न, इत्युक्ते षड्भावविकारयुक्तत्वम् अनित्यत्वम् इति तथा मास्तु। यस्मिन् पदार्थे तत्त्वं तावत् तथैव अस्ति इत्युक्ते तत्र परिणामः विकाराः भवन्तु नाम विकारेषु सत्सु अपि मूलभूतं तत्त्वं यदि न विनश्यति तर्हि सः पदार्थः नित्यः एव इत्येवं रीत्या नित्यशब्दस्य नित्यत्वस्य लक्षणं स्वीकर्तव्यम् इति वदति। अथवा न इदमेव नित्यलक्षणम् इत्युक्ते षड्भावविकाररहिताः नित्याः, षड्भावविकाररहितत्वं नित्यत्वम् इति तदस्तु नाम, परन्तु तदेव सर्वत्र इति न इदमेव नित्यलक्षणं। किं ध्रुवम् इत्युक्ते कूटस्थं, ध्रुवशब्दस्य कूटस्थम् इत्युक्ते कूटमिव तिष्ठति इति कूटस्थम् इति इतः पूर्वम् उक्तवान्। कूटः नाम अयोघनः, सः यथा वा तथैव वर्तते तस्मिन् तत्र कार्यागारे तावत् कर्मागारे तथैव अस्ति, अयोघनः तथैव अस्ति। तत्र अन्यानि अयांसि आगच्छन्ति गच्छन्ति, परन्तु मूले आधारत्वेन यः अयः पिण्डः अस्ति, अयोघनः यः अस्ति सः तथैव अस्ति। एवञ्च ध्रुवं कूटस्थम् अविचाली, विचालः न भवति। एवञ्च यत् ध्रुवं तत् अनित्यं, यत् कूटस्थं तत् अनित्यम्। अविचाली यस्य विचालः नास्ति सः, यत् ध्रुवं कूटस्थं सः नित्यः, नित्यमिति मया अन्यथा उक्तं। यत् ध्रुवं कूटस्थं तत् नित्यं, यत् अविचाली यस्य विचालः एव नास्ति सः नित्यः। अनपायः, अनपायी इत्युक्ते यस्य अपायः इत्युक्ते विश्लेषः, यस्य अपायः एव नास्ति अनपायी सः नित्यः। अनुपजनः इत्युक्ते यस्य उपजनः तत्र वृद्धिः इत्यादिकं नास्ति सः नित्यः। अविकारी विकारः नास्ति सः नित्यः। अनुत्पत्ति यस्य उत्पत्तिः एव नास्ति सः नित्यः। अवृद्धि इत्युक्ते यस्य वृद्धिः नास्ति सः नित्यः। अव्ययी अथवा अव्यययोगी, योगी इत्यस्य सर्वत्र अन्वयः। एवञ्च यस्य विषये तावत् व्ययः एव नास्ति स एव नित्यपदार्थः इति न। एवञ्च ध्रुवं नाम किम्? एतद् ध्रुवमिति सर्वे वदन्ति, परन्तु तदेव ध्रुवम् इति न इति वदति भाष्यकारः। यत् ध्रुवं कूटस्थं तत् नित्यं, यत् अविचाली तत् नित्यं, यत् अनपायोपजनविकारी तत् नित्यं, यत् अनुत्पत्ति तत् नित्यं,
यत् अवृद्धि तत् नित्यं, यत् अव्यययोगी तत् नित्यम् इति एवं मास्तु। अथवा नेदमेव नित्यलक्षणं ध्रुवं कूटस्थम् अविचाल्यनपायोपजनविकार्यनुत्पत्ति अवृद्ध्यव्ययोगी तत् यत् तत् नित्यमिति तदपि नित्यम् इति वदति। एवञ्च व्यवहारे एतदपि नित्यम् इति स्वीकर्तव्यं, तदपि नित्यं। तत्र परमार्थतः तावत् नित्यत्वस्य एतत् लक्षणं भवतु नाम, परन्तु व्यवहारकाले नित्यत्वं नाम एतत् व्यवहारकाले नित्यत्वेन स्वीकर्तव्यं। तदपि नित्यं। किं तत्? यस्मिन् तत्त्वं न विहन्यते। यत्र तावत् तत्त्वम् इत्युक्ते विकाराः भवन्तु नाम, तथापि मूलभूततत्त्वं यदि न विहन्यते, यदि तस्य हानिः न भवति, तर्हि तदपि नित्यं। किं पुनस्तत्त्वं? तत्त्वं नाम किं? तद्भावः तत्त्वं, तद्भावः तत्त्वम्। आकृतावपि तत्त्वं न विहन्यते। आकृतिः नाम तत्र अवयवसंस्थानं गृह्यताम्। घटत्वम् इत्युक्ते तत्र अस्मिन् द्रव्ये घटत्वं विद्यते इति कथम् अस्माभिः ज्ञायते इति पृष्टे तत्र अवयवसंस्थानविशेषः विद्यते। संस्थानेन व्यङ्ग्या विद्यते सा जातिः। अवयवसंस्थानम् इतः दूरतः अपगतं भवतु नाम, कदाचित् आगच्छतु नाम, तथापि घटत्वस्य व्यञ्जिका आकृतिः विद्यते किल, सा समानरूपा एव भवति। रजतं वा भवतु, मूलभूतं वस्तु रजतं वा भवतु, सुवर्णं वा भवतु, मृद्वा भवतु, सर्वत्र घटस्य कृते एकं संस्थानं विद्यते किल, तत् संस्थानं तावत् सर्वत्र भिन्नं न भवति। तदेव संस्थानं स एव सन्निवेशविशेषः यदा मृदि उपलभ्यते तदानीं मृद्घटः इति वदामः। तदेव संस्थानं यदि सुवर्णे उपलभ्यते तदानीं सुवर्णघटः, यदि रजते उपलभ्यते तर्हि रजतघटः इति। एवञ्च तत्त्वं न विहन्यते इति कारणात् आकृतिः अवयवसंस्थानं कथं विद्यते इत्युक्ते नित्या एव। अत्र उद्योते विशेषाः। तत्र इदानीम् अस्माभिः षड्भावविकाराः इति उक्तं किल, तेषामेव षड्भावविकाराणां निर्देशः शब्दान्तरेण भाष्यकारैः क्रियते। कथं? कूटस्थम् अविचाली अनपायोपजन विकार्यनुत्पत्त्यवृद्ध्यव्यययोगी यत् इति उक्तं किल। अत्र क्रमविपर्यासः भवति, परन्तु अत्र एतैः शब्दैः षड्भावाः एव निर्दिश्यन्ते, षड्भावविकाराः एव निर्दिश्यन्ते इति उद्योते नागेशभट्टाः वदन्ति। किञ्चित् पाठयामि। अथ अवयवसंस्थानरूपायाः जातिव्यञ्जिकायाः आकृतेः यावद्व्यवहारकालं मध्ये मध्ये उत्पत्तौ नाशेपि प्रकारान्तरेण नित्यत्वम् आह। एवञ्च अत्र अस्मिन् सन्दर्भे आकृतिशब्देन अवयवसंस्थानमेव गृह्यते। इदानीं घटत्वरूप आकृतिः इत्युक्ते घटत्वजातिरूपा आकृतिः नित्या इति सर्वे अङ्गीकुर्वन्ति, परन्तु अवयवसंस्थानरूपा आकृतिः विद्यते किल, सा अनित्या इत्येव सर्वेषां विश्वासः स्यात्। तद्विषये एव अनेन अनुच्छेदेन, अनेन वाक्येन भाष्यकाराः तद्विषये एव किं प्रकटीकुर्वन्ति इति पृष्टे नित्यत्वं प्रकटीकुर्वन्ति अन्येन प्रकारेण इति नागेशभट्टाः। अथ अवयवसंस्थानरूपायाः जातिव्यञ्जिकायाः आकृतेः, एतत् सम्यक्। तत्र व्यञ्जिका आकृतिः अवयवसंस्थानं, व्यङ्ग्या आकृतिः घटत्वादि जातिरूपा इति भेदः। आकृतेः यावद्व्यवहारकालं मध्ये मध्ये उत्पत्तौ नाशेपि, वस्तुतः उत्पद्यते तद्वत् नश्यति अपि, प्रकारान्तरेण नित्यत्वमाह भाष्ये अथवा इति। नित्यत्वलक्षणे ध्रुवपदस्यैव व्याख्यानं कूटस्थम् इति। एवञ्च ध्रुवं कूटस्थम् इति विद्यते। ध्रुवशब्दस्य कूटस्थशब्दस्यापि समानः एक एव अर्थः इति। विचालः तत्र अविचाली इति विद्यते किल। तत्र विचाली नाम कदाचित् चलनं भवति इति अर्थः सामान्यतया अस्माकं प्रतीयते, परन्तु नागेशभट्टाः वदन्ति रूपान्तरप्राप्तिः विचालः। यथा पयसः दध्यादिरूपता, अत्र
एवम् एव व्याख्यानं कर्तव्यं। किं कारणम्? एवं व्याख्याने कृते एव एतत् पदं सार्थकं भवति अथवा पुनरुक्तिः भवति। तत्र अविचाली इति उक्तं, ध्रुवम् इति उक्तं, कूटस्थं, तत्र ध्रुवपदं कथं, ध्रुवपदार्थः कथमस्ति इति पृष्टे विचालरहितः एव विद्यते। एवञ्च ध्रुवपदेन यः अर्थः उच्यते स एव अर्थः अविचाली इति पदेनापि उच्यते इति पुनरुक्तिः दोषः स्यात्। अतः अत्र विचालः नाम रूपान्तरप्राप्तिः। अविचाली नाम यस्य रूपान्तरप्राप्तिः नास्ति। कथं? यथा वा पयसः दध्यादिरूपता तथा यदि रूपान्तरप्राप्तिः न भवति तदानीं सः पदार्थः नित्यः। अनेन परिणाम अनित्यता परास्ता। एवञ्च परिणाम यदा तावत् यस्य पदार्थस्य परिणामः भवति सः पदार्थः अनित्यः इति विद्यते किल, तथा नास्ति इति परिणाम अनित्यता परास्ता। इत्युक्ते अन्ततः परमार्थतः तादृश अनित्यत्वलक्षणम् अङ्गीक्रियतां, परन्तु व्यवहारकाले यस्य परिणामः भवति सः सर्वोऽपि अनित्यः इति मास्तु इति रीत्या तादृश अभिप्रायेण उच्यते। अनेन परिणाम अनित्यता परास्ता। उत्पत्तेः सत्तापर्यन्तत्वात् अनुत्पत्ति इत्यनेन जन्मसत्तारूपौ भावविकारो निरस्तौ। इदानीम् अनुत्पत्ति इति विद्यते, अत्र क्रमः भिद्यते, परन्तु अनुत्पत्ति इति किञ्चित् अविकारी अनुत्पत्ति इति विद्यते। तत्र वस्तुतः उत्पत्तिशब्देन जायते इति जन्मरूपभावविकारः, परन्तु षड्भावविकारेषु जायते, वर्धते, वर्तते इति शब्दः विद्यते। वर्तते इत्यनेन सत्ता स्वीक्रियते। अत्र षड्भावविकाराणां ग्रहणमस्ति इति पूर्वम् अस्माभिः दृष्टं किल। तद्विषये नागेशाः वदन्ति वस्तुतः अनुत्पत्ति इति उत्पत्तिशब्दः एव विद्यते। उत्पत्तिशब्देन जायते इति जन्म एव स्वीकर्तुं शक्यते, तथापि अत्र उत्पत्तिशब्देन सत्ता इत्युक्ते वर्तते इत्यनेन यः अर्थः निर्दिष्टः सोऽपि अत्र गृह्यते। अनुत्पत्ति इत्यनेन जन्मसत्तारूपो भावविकारो निरस्तो। एवञ्च अनुत्पत्ति इत्यनेन उत्पत्तिरहितः तद्वत् सत्तारहितः एव नित्य यस्य उत्पत्तिः विद्यते, यस्य सत्ता विद्यते, तदुभयम् अनित्यम् इति उक्तं किल, तथा नास्ति। अनुत्पत्ति इत्यनेन जन्मसत्तारूपो भावविकारो निरस्तो। अवृद्धि इत्यनेन तृतीयः वृद्धिलक्षणः। तदनन्तरं वर्धते। इदानीं किं जायते वर्तते, अयं क्रमः जायते वर्तते वर्धते इति। वर्धते वर्तते तदनन्तरमेव वर्धते। वर्धते इति तृतीयविकारः। अवृद्धि इत्यनेन तृतीयः वृद्धिलक्षणः। एवञ्च तादृश वृद्धिरहितः एव पदार्थः नित्यः इत्यपि न। अनुपजन इति चतुर्थः परिणामः। तदनन्तरं परिणमते इति उक्तं किल, तस्य निरासः अनुपजनः। अनपाय इत्यनेन पञ्चमः अपचयः, क्षीयते इति उक्तं प्रथमम् अस्माभिः। एवञ्च अनपाय इत्यनेन अपायशब्देन क्षयः गृह्यते। तत्र अनपायि इत्युक्ते क्षयरहितः एव नित्यः इति विद्यते किल, तदपि न। अनपाय इति पञ्चमः अपचयः। एतद्रूपविकाररहितम् इति तदर्थः। अव्यय इति षष्ठः विनाशः। षष्ठः विकारः कः? नश्यति इति उक्तं। जायते, तदनन्तरं वर्तते, वर्धते, विपरिणमते, क्षीयते, नश्यति इति षड्भावविकाराः। एवञ्च अव्ययशब्देन अव्यययोगी इति उक्तम्। एवञ्च व्यययोगी यः विद्यते सः व्यययोगः भावविकारः। व्यययोगी अनित्यपदार्थः, अव्यययोगी एव नित्यपदार्थः इति विद्यते किल, तदपि न। अव्यय इति षष्ठः विनाशः। इदं च ब्रह्मविषयं नित्यत्वं। यावद्व्यवहारम् एकरूपस्थितपदार्थविषयं च। एवञ्च इदं नित्यत्वं षड्भावविकाररहितत्वं नित्यत्वम् इति कस्य विषये भवति इति पृष्टे ब्रह्मविषये भवति। अथवा यावद्व्यवहारं, तत्र व्यवहारकाले व्यावहारिककाले आरम्भप्रभृति अन्तपर्यन्तं यः पदार्थः अनुस्यूततया वर्तते तस्य विषये एतादृश षड्भावविकाररहितत्वम् इति सङ्गच्छते।
परन्तु एतद् भिन्नविषये अन्यत्र व्यवहारे तावत् एतादृशविकाररहिताः एव नित्याः इति मास्तु। परन्तु यत्र तत्त्वस्य हानिः न भवति, मूलभूततत्त्वस्य हानिः, तत्त्वं नाम तस्य भावः तत्त्वं, तस्य भावः कुत्र न विहिन्यते, आकृतावपि न विहिन्यते, अतः आकृतिः इति संस्थानं गृह्यते, तदपि नित्यमेव इति एतावता उक्तम्। अयमेव न नित्यशब्दार्थः प्रवाहाविच्छेदे अतादृश्यपि नित्यत्वव्यवहारात् इत्याह भाष्ये। तदपि इति यस्मिन् तत्त्वम् इति यस्मिन् विहतेपि तद्वृत्तिधर्मः न विहन्यते, यस्मिन् तत्त्वं विहन्यते इत्यस्य घटपदार्थः विद्यते, घटपदार्थम् आश्रित्य एव घटत्वजातिः विद्यते, घटपदार्थं द्रव्यम् आश्रित्य एव तत्र अवयवसंस्थानं विद्यते, तदुभयं तत्रैव विद्यते। परन्तु तस्मिन् नष्टेपि आश्रयभूतद्रव्ये नष्टे अपि व्यञ्जिकायाः आकृतेः तत्त्वं न विहन्यते, व्यञ्जिकायाः तत्र व्यङ्ग्यायाः आकृतेः अपि तत्त्वं न विहन्यते। यस्मिन् विहतेपि इत्युक्ते घटद्रव्ये विहतेपि तद्वृत्तिधर्मः न विहन्यते, तद्वृत्तिधर्मः घटत्वं जातिः न विहन्यते, तदेव किमित्युच्यते तत्त्वं। यस्मिन् तत्त्वं न विहन्यते तदपि नित्यम् इति। प्रवाहनित्यता च अनेन उक्ता, तन्नाशेपि तद्धर्मः न नश्यति, आश्रयप्रवाह अविच्छेदात् इति भावः। अतः प्रवाहः तावत् अनुस्यूततया विद्यते, नद्यां प्रवाहः तावत् अनुस्यूततया विद्यते, तद्वत् एतत् सर्वम् अनित्यता विद्यते इति। एवञ्च सिद्धे शब्दार्थसम्बन्धे इत्यत्र अर्थशब्देन आकृतिः अपि गृह्यताम्, आकृतिशब्देन जातिः वा गृह्यताम्, आकृतिशब्देन तत्र व्यञ्जकम् अवयवसंस्थानं वा गृह्यताम्, अथवा तत्र अर्थशब्देन द्रव्यं गृह्यताम्, द्रव्यशब्देन घटपदार्थः गृह्यताम्, द्रव्यशब्देन मूलभूतं वस्तु इत्युक्ते मृत् गृह्यताम्। सर्वत्र सिद्धे शब्दे अर्थे सम्बन्धे इति अयं क्रमः, अयम् अन्वयः सम्भवत्येव इति उक्तम्। तदनन्तरं भाष्यकाराः अथवा किं न एतेन इदं नित्यम् इदम् अनित्यम् इति। वयं तावत् वैयाकरणाः, अस्माकं किं नित्यं किम् अनित्यम् इति नित्यत्व अनित्यत्व लक्षणकथनं मम कार्यं नास्ति। अहं सिद्धे शब्दे अर्थे सम्बन्धे इति वदामि। एवञ्च तत्र किं वस्तु नित्यम्, आकृतिः नित्या अथवा द्रव्यम् अनित्यम् इति इतरशास्त्रेषु विचारः क्रियतां नाम, तत्र सिद्धान्ते नित्यत्वेन यदि आकृतिः गृह्यते तर्हि अत्र सिद्धे शब्दार्थसम्बन्धे इत्यत्र अर्थशब्दस्य आकृतिः एव वाच्या। तत्र नित्यशब्दे तत्र द्रव्यं नित्यं यदि सिद्धान्तः तर्हि अत्र सिद्धे शब्दार्थसम्बन्धे इत्यत्र अर्थशब्देन द्रव्यं गृह्यताम्। एवञ्च अर्थे नित्ये इत्येव अहं वदामि। कीदृश अर्थे नित्ये इति तावत् इतरशास्त्रानुरोधेन स्वीक्रियतां, अस्माकं तत्र सम्बन्धः नास्ति इति उक्त्वा समापयन्ति। अथवा किं न एतेन इदं नित्यम् इदम् अनित्यम् इति यत् नित्यं तं पदार्थं मत्वा एष विग्रहः क्रियते सिद्धे शब्दे अर्थे सम्बन्धे च। एवञ्च सिद्धे शब्दे अर्थसम्बन्धे इत्येतादृशरीत्या कथनस्य आवश्यकता नास्ति इति। तदनन्तरं कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः सम्बन्धश्च। इदानीं शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धः अपि नित्यः इति कथं ज्ञातुं प्रभवामः इति तद्विषये विचारः समनन्तरं पश्यामः। श्रीगुरुभ्यो नमः।